स्वस्ति श्रीमदखिलभूमण्डलालङ्कारत्रयस्त्रिंशत्कोटिदेवता सेवितः श्रीकामाक्षी देवी सनाथः श्रीमदेकाम्रनाथः श्रीमहादेवी सनाथः श्रीहस्तिगिरिनाथ साक्षात्कार परमाधिष्ठान सत्यव्रतनामाङ्कितकाञ्ची दिव्यक्षेत्रे शारदामठसुस्थितानाम् अतुलितसुधारसमाधुर्यकमलासनकामिनी धम्मिल्लसम्फुल्लमल्लिका मालिका निष्यन्दमकरन्दझरी सौवस्तिक वाङ्निगुम्फविजृम्भणानन्दतुन्दिलितमनीषिमण्डलानाम् अनवरताद्वैतविद्याविनोदरसिकानाम् निरन्तरालङ्कृतीकृतशान्तिदान्तिभूम्नाम् सकलभुवनचक्रप्रतिष्ठापक श्रीचक्रप्रतिष्ठा विख्यातयशोऽलङ्कृतानाम् निखिलपाषण्डषण्डकण्टकोत्पाटनेन विशदीकृतवेदवेदान्तमार्गषण्मतप्रतिष्ठापकाचार्याणाम् श्रीमत्परमहंसपरिव्राजकाचार्यवर्य श्रीजगद्गुरु श्रीमच्छङ्कर भगवत्पादाचार्याणाम् अधिष्ठाने सिंहासनाभिषिक्त श्रीमच्चन्द्रशेखरेन्द्र सरस्वती संयमीन्द्राणाम् अन्तेवासिवर्य श्रीमज्जयेन्द्र सरस्वती संयमीन्द्राणाम् तदन्तेवासिवर्य श्रीमच्छङ्कर विजयेन्द्र सरस्वती श्रीपादानाम् च पादारविन्दयोः साष्टाङ्गम् प्रणामः।